श्री विष्णु सहस्रनाम स्तोत्रम पार्ट 3 अतुलच्चरभो भीमत्समयज्ञो हविर्हरिः अतलच्चरभो भीमस्समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सकः महीधरो महाभागो वेगवानमितासनः उद्भवः क्षोभनो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विगर्ता कखनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानतो ध्रुवः परर्तिः परमस्पष्टः सुष्ठः पुष्टः सुभेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणवपृदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः रुधिर्सुदर्शनकालपरमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्ताणुप्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामकः नक्षत्रनेमिर्नक्षत्री शमः क्षामः समीहनः यज्ञो महेश्यज्ञ क्रतुःसहस्रं सदां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुकोशः सुखदः सुहृद् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुद्धर्मगृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः कपस्सिनेमि सत्त्वत्तः सिंहो मूदमगेश्वरः कपस्सिनेमि सत्त्वस्तः सिंहो भूतमगेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतभः सोमपुरुजित्पुरुषोत्तमः विनयो जयः सत्यसन्तो दासार्हः सात्वतां पतिः सोमपोमृतपः सोमपुरुजित्पुरुषोत्तमः विनयो जयः सत्यसन्तो दासार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिरनन्दात्मा महाततिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्रदसात्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो कबीरो गगनो गुप्तचक्रगदाधरः वेदास्वाङ्गो जितकृष्णो दृढः सङ्घर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुतः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुतन्वाकण्डपरशुर्दारुणो द्रविणप्रतः दिवस्पृक् सर्वदृक्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः सामनिर्वाणं भेषजं भिषक् सन्न्यासकृत्समशान्तो निष्ठा शान्तिपरायणम् सुभाङ्गशान्तदस्रष्टा कुमुदकुवलेशयः कोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृतात्मा संक्षेप्ता क्षेमकृत्शिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीधः श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकरश्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गसदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजिदात्मा विधेयात्मा सत्कीर्तिचिह्नसंशयः
उत्तीर्णः सर्वदच्चक्षुरणीशः शाश्वतस्थिरः पूषयो भूषणो भूतिर्विशोगशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतितरः प्रत्युम्नो मितविक्रमः कालनेमिनिहा वीरः सौरिर्शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृताकमः अनिर्देश्यवपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मा ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तवस्तव प्रियस्तोत्रं श्रुतिस्तोतारणप्रियः स्तव्यस्तव प्रियस्तोत्रं श्रुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवतीर्थकरो वसुरेता वसुप्रतः वसुप्रतो वासुदेवो वसुर्वसुमनाहविः सत्कृतिः सद्बुद्धिः सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवाससुयामनः भूतावासो वासुदेव सर्वासनिलयो नलः दर्पः दर्पतो दृप्तो दुर्धरो दापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सदमूर्तिः सदाननः एकोनैकः सवक्कः किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गसन्दनाङ्गदी वीरः विषमशून्यो कृताचीरचलच्चलः अमानीमानुदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधामेधजो धन्य सत्यमेधाधराधरः तेजो वृषोदितितरः सर्वशस्त्रप्रदाम्बरः प्रग्रहो निग्रहो व्यग्रो नैगशृङ्गो गदाक्रजः चतुर्मूर्तिश्चतुर्बाहुः चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकभात् समावर्तो निवृतात्मा दुर्जयो दुरधिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोकसारंगः सुदन्तु सन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृताकमः उद्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः अर्गोवाच सनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्ववाकीश्वरेश्वरः महाक्रतो महाकर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्दपर्जन्यः पावनो निलः अमृतासो मृदवभुः सर्वज्ञः सर्वतोमुखः सुलभसुहृदसिद्धशत्रुजिच्चतुर्जापनः नेत्रोतोदुम्बरोश्वत्तश्चानूरान्ध्रनिषूजनः सुलभसुहृदसिद्धशत्रुजिच्चतुर्तापनः नैक्रोतोदुम्बरोश्वत्तश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैता सप्तवाहनः अमूर्तिनो रणगोचिन्त्यो भयगृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अतृदस्वतृदस्वास्ये प्राग्वंसो वंशवर्धनः पारपृत्कथितो योगी योगी सर्वकामतः आश्रमक्षमक्षामः सपर्णो वायुवाहनः पारपृत्कथितो योगी योगी सर्वकामतः आश्रमश्रमणः क्षामः सपर्णो वायुवाहनः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्तो नियमो यमः सत्त्ववान् सात्विकः सत्यधर्मपरायणः अभिप्रायप्रियार्होर्ह प्रियकृत्प्रीतिवर्तनः विहाय सगतिर्ज्योतिः सुरुचिर्विदभुक्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः आनन्दो हुतभुग्भोक्ता सुखतो नैकचोक्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमत्पुतः सनातनधमः कपिलः कपिरव्ययः स्वस्तिः स्वस्ति दक्षिणः
अरौद्रकुण्डली चक्री विक्रम्यूर्जितशासनः सप्ताधिकसप्तसहस्रशिशिरः अग्रूरपेशलो दक्षो दक्षिणः शमिनाम्बरः विद्वत्तमो वीतभयपुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्नवासनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः आनन्दरूपो नन्दश्रीजितमन्युर्भयाभगः चतुरश्रो कबीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रचिराङ्गतः जननो जनजन्मादिर्भीमो भीमपराक्रमः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गतः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पहासप्रजागरः ऊर्ध्वगः सत्पदाचारप्राणदप्रणवप्रणौ प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिः भूर्भुवस्वस्तरस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यज्ञी यज्ञभुक्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यम् अन्नमन्नादयेम च आत्मयोनिः स्वयं जातो वैकानसामकायनः देवकीनन्दनस्रष्टा क्षितीचष्पापनासनः शङ्खप्रनन्दकी चक्री सार्ङ्गधन्वागदातरः रदाङ्गपाणिरक्षोभ्यः सर्वप्रकरणायित ॐ नम इति वनमाली गदीशार्गी शङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीचार्गी शङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीचार्गी शङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु।